नारायणा अखिल गुरो भगवन्नमस्ते नारायणीयम् दशकम् ऐम्बत्यञ्ज काळीयमर्धनम् अथ वारिणिघोरतरम् पणिनम् प्रतिवारयितुम् कृदधीर्भगवन् ऋतमारीदतीरगनीपदरुम्

गुरुबारविकम्बि विजृम्बिजल परिमज्जयति स्मदनुषदगम् तडिनी झडिति सुडगोषवती। अददिच्छुबिदिच्छु परिच्छुबिद भ्रमितो दर नादबरैः उदकादुदका कोतु पान्दमशान्दशान्दमनाः पर्णशृङ्गसहर्ष विनिष्टुमर पुरदपणिनम् समलोग यदा बहुशृङ्गिन शैलमिव ज्वलदक्षि परिचरदुग्रविश श्वशनोष्म बर स महाबुजगः परिदस्य भवन्दम अनन्द फलम् सुडचेष्टमहो अविलोक्य तडगामिनि प्रजगे कतलेऽप्यनिमित्तशदम् समुदीच्य ग्यमुनाम् पशुपाः अखिलेषु विभो भवदीय दशाम् अवलोक्य जिहासुषु जीवबरम् फणिबन्धनमाशु उदगम्यद हासजुषा भवता धिरुह्य तथ फणिराच न ननृते भवता मृदु पादरु च कलसिञ्चितनो पशुपास्तु शुश्रुमुनयो ववृषुः कुसुमानि सुरेन्द्रगणाः यि नृत्यदिमारुदगेह पते परिपाहि स माम् सर्वत्र गोविन्द नाम सङ्गीर्तनम् गोविन्दा गोविन्द नारायणा अखिल भगवन् नमस्ते हरे ಕೃಷ್ಣ ಗುರ್ವಾರಪ್ಪ ನಾರಾಯಣ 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 ಲೋಕಸಮಸ್ತ ಸುಖಿ ಸುಖಿನೋ ಭೋ ಲೋಕಸಮಸ್ತ ಸುಖಿ ಸುಖಿನೋ ಭ ಲೋಕಾಸಸ್ತ ಸುಖಿ ಸುಖಿನೋ ಭೋ ಹೇ ಕೃಷ್ಣ ಗುರ್ವಾಯಪ್ಪ